वक्तुं न शक्नुमः न श्वः इति भविष्यकालार्थं स्वीकुर्मः चेत् श्वः भवम् इति वक्तुं न शक्यते। तेन कारणेन अत्र श्वः इत्यस्य ह्यः इत्यर्थः स्वीकरणीयः भवति। कुत्रचित् अस्ति तथा, सामान्यव्यवहारे नास्ति। तर्हि तत्र श्वः इति श्वः भवम् इत्यर्थे श्वस् इति शब्दः, श्वस् इति शब्दात् ठञ् प्रत्ययः। श्व ठञ् तुटागमः च, श्वसस्तुट् च, श्वसस्तुट् च अर्थात् ठञ् प्रत्ययः तुट्टागमः। तर्हि श्वा श्वस् इति भवति। श्वस् श्वस् त तुट्टागमे किम् अवशिष्यते? त इति अवशिष्यते। तुट्टागमे त इति अवशिष्यते। तर्हि श्वा श्वस त ठञ्, श्वस त ठञ्। ठञ् इत्यस्य ञकारस्य इत्, ठकारस्य स्थाने इक आदेशः। तर्हि श्वा श्वस त इक। इदानीम् अनेन सूत्रेण, केन सूत्रेण? द्वारादीनां च इति सूत्रेण आदिवृद्धिनिषेधः। श्वा इति भवितुमर्हति, परन्तु तत्र निषेधः। अनन्तरं वकारपूर्वम् ऐ च आगमः। वकारपूर्वं तु औ भवति। तर्हि श वकारपूर्वम् औ, तर्हि श औ, पुनः वस इति अवशिष्यते। वस, तर्हि श औ वस त इक, त इक। किं किं भवति इदानीं? श औ शौ, शौ वस्, शौवस् त, शौवस्त इक, शौवस्तिक इति भवति। शौवस्तिक इति रूपं भवति। शौवस्तिक इति प्रातिपदिकं भवति। श औ वस् त इक, शौवस्तिक। अरे, अन्ये त्रयः जनाः अप्रत्यक्षाः जाताः वर्गात्। अस्तु, तर्हि किं किं भवति पुनरेकवारं पश्यतु। श औ वस, श औ वस शौवस्त इक, शौवस्तिक इति रूपं भवति, प्रातिपदिकं भवति। तस्मात् प्रातिपदिकात् किं भवति? शौवस्तिक इति प्रातिपदिकात् सुप्रत्यये अमादेशे पूर्वरूपे शौवस्तिकम् इति रूपं भवति। शौवस्तिकम्। सन्धिवेलादृतु नक्षत्रेभ्यो अण् इति अग्रिमं सूत्रम्। सन्धिवेलादृतु नक्षत्रेभ्यो अण्। सन्धिवेला, सन्धिवेला इति अस्ति। सन्धिवेलादृतु
नक्षत्रेभ्यः इति एकं पदम् सन्धिवेलादृतु नक्षत्रेभ्यः इति सन्धिवेल इति शब्दः सन्धिवेलायाम् इत्यर्थः सन्धिवेला इत्युक्ते सन्ध्यासमयः इत्यर्थः सन्धिवेला इत्युक्ते दिनरात्रयोः यत्र सन्धि भवति तेन कारणेन सन्ध्या इति उच्यते सन्ध्याकालः इति किमर्थं वदति सन्ध्या इति एतेन कारणेन वदति सः कालः सन्धिकालः कस्य सन्धिकालः तयोः सन्धि दिनरात्रयोः सन्धि तेन उषः सन्ध्या सायं सन्ध्या इति सन्ध्याद्वयम् प्रातःकालेपि सन्ध्या इत्येव उच्यते किमर्थं तत्र उषः सन्ध्या भवति उषः सन्धिकालः सायंकाले चेत् सायं सन्ध्या तर्हि सन्ध्या इति वस्तुतः प्रातःकाले तेन कारणेन सन्ध्यावन्दनम् इत्युच्यते न सन्ध्यावन्दनम् इति प्रातःकाले अपि भवति खलु सन्ध्यावन्दनम् इति सायंकाले एव करणीयम् इति नास्ति किमर्थं तत्र उषः सन्ध्या भवति अनन्तरं सायं सन्ध्या भवति एकनिमेषः तर्हि सन्धिवेला पुनः ऋतु सन्धिवेला ऋतु पुनः किमस्ति नक्षत्र सन्धिवेला किं किमस्ति सन्धिवेलादिभ्यः सन्धिवेला सन्धिवेला ऋतु नक्षत्रेभ्यः इति ऋतुवाचकशब्देभ्यः सन्धिवेलात् ऋतुनक्षत्रेभ्यः एतेभ्यः किं भवति कालविशेषवाची सन्धिवेलादि गणपठितशब्देभ्यः तत्र कथं भवति सन्धिवेलादि अस्ति सन्धिवेलादि इति अस्ति ऋतु अस्ति तर्हि सन्धिवेलादि ऋतु इति तत्र यणादेशः भूत्वा सन्धिवेलाद्यऋतु इति शब्दः भवति सन्धिवेलाद्यऋतु इति नक्षत्रेभ्यो अण् इति तर्हि सन्धिवेलादिगणपठितशब्देभ्यः ऋतुवाची शब्देभ्यः नक्षत्रवाची शब्देभ्यः इति भवति सन्धिवेलादिगणपठितशब्देभ्यः ऋतुवाचकेभ्यः नक्षत्रवाचकेभ्यः च अण् प्रत्ययः सन्धिवेलादिभ्यः ऋतुभ्यः नक्षत्रेभ्यः च कालवृत्तिभ्यः कालवृत्तौ वर्तमानेभ्यः इत्यर्थः कालवाचकशब्देभ्यः इत्यर्थः कालवृत्तिभ्यः इत्युक्ते कालवाचकेभ्यः इत्यर्थः कालवाचकेभ्यः कालवाचकेभ्यः अण् प्रत्ययः स्यात् सन्धिवेलायां भवम् इत्यर्थे सान्धिवेलम् इति शब्दः सन्धिवेलायां भवम् इत्यर्थे किं भवति सन्धिवेला इति शब्दः सन्धिवेला शब्दात् अण् आदिवृत्ति यस्य इति च इति आकारलोपः सान्धिवेल सान्धिवेल सुप्रत्यय अमादेशे पूर्वरूपे सान्धिवेलम् अग्रिमं ग्रैष्मं ग्रीष्मे भवम् ग्रीष्मे भवम् इत्यर्थे ग्रैष्मं स्पष्टमस्ति ऋतुवाचकशब्दः आदिवृद्धि ग्रीष्म ग्रैष्म यस्य इति च इति आकारलोपः ग्रैष्म ग्रैष्मम् नक्षत्रवाचकशब्दः अस्ति तैषम् तैषम् इति अस्ति
तिष्ये भवम्, तिष्ये भवम् इत्यर्थे तिष्ये इति नक्षत्रवाचकशब्दः, तिष्य पुष्ययोः इत्यादि वयं पठितवन्तः। तिष्य, तिष्ये भवम्, तत्र किं भवति? तिष्ये भवम् इति अण् प्रत्ययः, तिष्य अ आदिवृद्धि तैष्य अ, तैष्य शब्दस्य यकारस्य लोपः भवति। यस्य दिश इति अकारलोपः, यकारस्य लोपः तिष्यपुष्ययोः नक्षत्राणि इति वार्तिकेन, तिष्यपुष्ययोः नक्षत्राणि इति वार्तिकेन यकारस्यापि लोपः भवति। तर्हि किं भवति? तैष अ, तैष अ, तैष सुप्रत्ययामादेशे पूर्वरूपे तैषम् इति भवति। सन्धिवेलादिगणपठितशब्दाः सन्ति खलु, तर्हि सन्धिवेला गणं दर्शयति। सन्धिवेला, सन्ध्या, अमावास्या, त्रयोदशी, चतुर्दशी, पौर्णमासी, प्रतिपत् इति एते सर्वे शब्दाः सन्धिवेला गणपठितशब्दाः। तर्हि सन्ध्यायां भवम् इत्युक्ते सान्ध्यम्, अमावास्यां भवम् इति आमावास्यं, त्रयोदशी इत्युक्ते त्रायोदश्यम् इत्यादि उदाहरणानि भवन्ति। पौर्णमस्यम् इति पौर्णमसः, पौर्णमस्यं नद्या भवति, पौर्णमसः इति भवति। त्रयोदशः, त्रायोदशः, चतुर्दशः, चतुर्दशम् इत्यादि। चतुर्दश्यां भवति इति अर्थे चतुर्दशः, पौर्णमस्यां भवति इति कृते पौर्णमसः, प्रतिपद, प्रातिपद इति। गणसूत्रमस्ति संवत्सरात् फलपर्वणोः इत्यपि। संवत्सर शब्दः, फल शब्दः, पर्व शब्दः, एतेभ्यः अपि अण् प्रत्ययः भवति। संवत्सर, फल, पर्व एतेभ्यः एतेभ्यः शब्देभ्यः एतेभ्यः शब्देभ्यः अपि एतेभ्यः शब्देभ्यः अपि किं भवति? तत्र अण् प्रत्ययः। सांवत्सरम् इति शब्दः, सांवत्सरम् इति शब्दः। संवत्सरे भवम् इत्यर्थे सांवत्सरम् इति। सांवत्सरं फलम्, सांवत्सरे भवम्, सांवत्सरम्, संवत्सरे फलम् इत्यर्थः। संवत्सरं, संवत्सरं फलं, फलपर्वणोः। अरे तथा नास्ति, क्षम्यताम्। संवत्सरात् फलम् इत्यर्थे पर्व इत्यर्थे अस्ति। ओ एवं, संवत्सरात् फलम् इत्यर्थे पर्व इत्यर्थे। संवत्सर फल, संवत्सरे यद् भवति भवे फलं, संवत्सरे भवं फलं संवत्सरं, संवत्सरे फलं, संवत्सरे भवं पर्व संवत्सरम्। ममैव ध्वनिः श्रूयते। संवत्सरं फलं, संवत्सरं पर्व इत्यर्थः। संवत्सरे भवम् इत्यर्थे अण् प्रत्ययः संवत्सरम्। सांवत्सरिकम् अन्यत्, सांवत्सरिकम् इति भिन्ने अर्थे भवति। ठञ् प्रत्ययः अत्र नास्ति, सांवत्सरिकं भिन्नं। तत्कालात् ठञ् इति अर्थे, अन्यत् सर्वं सांवत्सरिकं भवति। यदा फलम् अनन्तरं पर्व, एतस्मिन् एतयोः द्वयोः अर्थयोः सांवत्सरम् इति भवति। तद्विहाय अन्यत् सर्वं किं भवति? सांवत्सरिकम्। तर्हि भवतां परीक्षा अस्ति, सांवत्सरिकी परीक्षा, सांवत्सरिकी परीक्षा इति भवति।
संवत्सरिकी परीक्षा। संवत्सरिकी परीक्षा इति इदानीम् एकः सङ्कल्पः, इदानीं नास्ति तदग्रे। संवत्सरिकी परीक्षा इति परीक्षा एव न भवति इतः परं। संवत्सरिकम् इति संवत्सरिकी परीक्षा इति यथा भिन्नार्थे संवत्सरिकी इति भवति। अस्तु। प्रावृष एण्यः इति एण्य प्रत्ययः विद्यते। एण्य इति प्रत्ययः। प्रावृष एण्यः इति द्विपदं सूत्रम्। प्रावृष एण्यः इति द्विपदं सूत्रम्। प्रावृषः एण्यः। प्रावृट् प्रावृट् इति शब्दः वर्षा इत्यर्थः। प्रावृट् इत्युक्ते वर्षा वर्षा। प्रावृष प्रावृट् प्रावृषौ प्रावृषः इति शब्दः भवति। षकारान्त प्रावृष शब्दः मूलप्रातिपदिकं प्रावृष्। प्रावृष् इत्यतः ऋतुवाची शब्दः अस्ति एषः प्रावृष् इति वर्षा। प्रावृष् इति शब्दात् किं भवति? तस्मात् किं भवति? अन्न भवति स्म पूर्वसूत्रेण ऋतुवाचकः शब्दः इति कृत्वा अण् प्रत्ययः भवति स्म। तस्य अपवादरूपेण अत्र कः प्रत्ययः विधीयते? एण्य। प्रावृषि भवः इत्यर्थे प्रावृषेण्यः इति रूपम्। प्रावृषि भवः वृष्टिकाले यद् भवति तत् इत्यर्थे प्रावृषेण्यः इति शब्दः। प्रावृषेण्यः मण्डूकः। प्रावृषेण्यः मण्डूकः। वर्षाकाले मण्डूकाः भवन्ति, तर्हि प्रावृषेण्यः मण्डूकः भवति खलु। वृष्टिकाले नगरे न भवति, ग्रामेषु भवति। नगरे तु मानवानामेव जीवनार्थं स्थानं नास्ति चेत् कुतः मण्डूकाः? मानवाः एव मण्डूकाः इव जीवन्ति अत्र। तर्हि मानवानामेव प्रावृष एण्यः, प्रावृष एण्यः इति। प्रावृषि एण्यः इति किमपि नास्ति। प्रावृषि प्रावृष् इति शब्दः। प्रावृष इति शब्दात् किं भवति? प्रावृष् एण्य प्रावृषेण्य सुप्रत्यये ऋते विसर्गे प्रावृषेण्यः इति रूपम्। वर्षाभ्यष्ठक् इति सूत्रम्। वर्षाभ्यष्ठक् वर्षाभ्यष्ठक् वर्षाभ्यः वर्षासु साधु वार्षिकं वासः। तत्र किमस्ति? कः अर्थः? वर्षाभ्यः ठक् कालात् इति अनुवर्तते। केवलं कालात् इति अनुवर्तते। अन्ये सर्वे अधिकाराः सन्ति। शेषे तद्धिताः इत्यादि अधिकाराः भवन्ति अत्रापि। तर्हि वर्षासु साधु इति अस्ति। वर्षा इति प्रातिपदिकात् किं भवति? वर्षा इति प्रातिपदिकात् ठक् प्रत्ययः भवति इत्यर्थः। ठक् प्रत्ययः। एतदपि पूर्वोक्तसूत्रस्य अपवादः। सन्धिवेलादृतु नक्षत्रेभ्यो अण् इति सूत्रस्य अपवादः अस्ति। तर्हि बहुवचनान्त तत्र वर्षाः वर्षाभ्यः इति अस्ति खलु। वर्षाभ्यः इति बहुवचननिर्देशः। वर्षाभ्यः इति बहुवचननिर्देशः। तेन बहुवचनं यत्र विवक्षा भवति ततः इत्यर्थः। तत्र बहुवचनान्तता वर्षा शब्दस्य बहुवचनान्तता भवति। वर्षाः इत्येव भवति। तत्र तस्य बहुवचनत्वं तु नित्यमस्ति। तत्र विदितमस्ति, प्रसिद्धमस्ति। वर्षासु वर्षायाम् इति सामान्यतः न वदति, वर्षासु इत्येव वदति। नित्यबहुवचनान्तः। तृतीयार्थौ वर्षा शब्दः
नित्यं बहुवचनान्तः इति अस्ति। अप्सु मन समासिकता वर्षाणां बहुत्वम् इति लिङ्गानुशासनसूत्रात् इति। अप्सु मनस्समासिकता वर्षाणां मनः समासिकता वर्षाणां बहुत्वम् इति अस्ति। स्त्रियां प्रावृट् स्त्रियां भूम्नि वर्षाः इति अमरकोशः। अर्थात् वर्षाः इति शब्दः नित्यबहुवचनान्तशब्दः। अत्र वर्षा अस्ति इति वक्तुं न शक्यते, अत्र वर्षाः सन्ति इति वक्तव्यम्। वर्षा अस्ति इति प्रयोगः अशुद्धः, वर्षाः सन्ति इति योग्यः प्रयोगः। तर्हि वर्षासु इदानीं साधु इत्यर्थे किं भवति? साधु इति योग्यम् इत्यर्थे वर्षाकाले किमपि करणीयं, कथञ्चित् किमपि ट्रीट्मेण्ट् वा चिकित्सा वा तादृशं करोति तर्हि वर्षासु साधु इत्यर्थे वार्षिकम् इति प्रयोगः। वार्षिकं वासः, वार्षिकं वासः इत्युक्ते वासः इति वस्त्राणि इत्यर्थे। तत्र वासः इति नपुंसकलिङ्गशब्दः अस्ति, निवासः इति पुल्लिङ्गशब्दः नास्ति, ज्ञातं खलु? वासः वाससि वासांसि इति वासशब्दः, तत्र वासः इति नपुंसकलिङ्गः शब्दः। वस्त्रम् इत्यर्थः। वार्षिकं वस्त्रम् इत्युक्ते वर्षे एकवारं प्रक्षालनीयं वस्त्रम् इति अर्थः नास्ति, वर्षाकाले धर्तुं योग्यं वस्त्रम् इति। कः अर्थः? वर्षाकाले धर्तुं साधु इत्यर्थे वार्षिकं वस्त्रम् इत्यर्थे वार्षिकं वासः। अन्यथा तादृशमपि वस्त्राणि सन्ति चेत् भवन्तः होस्टेल् निवासिनः सत्वरं गत्वा आनयन्ति, कारणं प्रक्षालनं न करणीयं खलु। वर्षे एकवारमेव प्रक्षालनीयम् तत्र नास्ति। तत्र एतस्य आशयः अस्ति वर्षाकालस्य कृते योग्यवस्त्राणि इति। तदर्थे वासः इति नपुंसकलिङ्गः शब्दः। वासः इति नपुंसकलिङ्गशब्दः। वासांसि जीर्णानि यथा विहाय, स्मरति खलु? नवानि गृह्णाति नरोपराणि तथा विहाय, तथा किमस्ति? तथा शरीराय अन्यानि संयाति नवानि देहि इति अस्ति। तर्हि तत्र अस्ति खलु वासांसि इति शब्दः, तस्य एकवचनमस्ति एषः वासः। वासः वाससि वासांसि इति। वासांसि जीर्णानि यथा। अस्तु, वर्षा इति शब्दः, वर्षा इति शब्दः, वर्षा शब्दात् ठक् कित् अस्ति? आदिवृद्धि वा इकादे इक, वार्षा इक आकारस्य लोपः, वार्षिकम् इति रूपं भवति। वार्षिकं वासः इति। कालात् साधु पुष्प्यत्पच्यमानेषु इति साध्वर्थे इति उक्तमस्ति। तर्हि तत्र साधुः इति सूत्रम् इति अस्ति एकं सूत्रम्। अत्र साधु अर्थः कुतः प्राप्तः? कारणं तत्र संशयः एवमस्ति, तत्र साधुः इति एकं सूत्रमस्ति, तस्मात् साधु इति भवति अर्थः। परन्तु एका समस्या अस्ति, तत्र साधुः इति सूत्रं शैक्षिकप्रकरणे नास्ति। तेन कारणेन अत्र साधु इति अर्थः
अत्र साधु इति अर्थः तत्र साधु इति सूत्रात् न प्राप्नोति। किमर्थं? तत्र साधु इति सूत्रं शैक्षिकप्रकरणे नास्ति। तर्हि तत्र किं भवति? तथापि तत्र किं कालात् साधु पुष्पत्यपच्यमानेषु इति सूत्रम्। तस्यात् सूत्रसङ्ख्या अस्ति 4343। वयं पठामः अग्रे तत्सूत्रम्। 4343 इति सूत्रात् साधु इत्यस्य अधिकारः अत्र आनयति इति साध्वर्थे इति आचार्यः किञ्चित् विवरणं करोति तत्र। ननु तत्र साधुः इति साध्वधिकारस्य शेषाधिकारबहिर्भूतत्वात् कथं साध्वर्थे अयं प्रत्ययः इत्यत आह। इत्युक्ते कालादिति साध्वर्थे इति साध्वर्थेपि ठक् इति अस्य जाताद्यर्थेषु शैक्षिकेषु अन्तर्भावादिति भावः। तत्र एवम् अर्थः स्वीकरणीयः इति तस्य आशयः। इति वर्षाभ्यष्ठक् इति सूत्रेण सह वयम् अद्य अत्र समापयामः।